ओम मुत्रचिंदेश्वराय नमः निर्माल्यं विसृज्याः सत्यो जातं प्रपद्यां सत्यो जाताय वै नमो नमः भवे भवेनाथ भवे भवस्वाहं भवोद्भवाय नमः कामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमो कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रबलाय नमो सर्वभूतधनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोर घोरद्रेभ्यः सर्वेभ्यः सज्जिताति सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमण्ये बाहुतो दशवे नमः नमस्ते धर्मणे बाहुभ्यां तदे नमः यादशस्य पदमाशिवं भवदे तनुः शिवासरव्या यातवदेनो रुद्रमणयः यादे रुद्र शिवादनोरघोरा पापगास्नि तयान तन्वासन्तम या गिरिसन्तापिदासे यामिषङ्गिरन्दसे व्रजस्वे शिवाङ्गिरत्रदाङ्कुरमायिकं स्वेः पुरुषञ्ज्योत शिवे नमजाद्वागिरिराज्यावदांसे यथा न सर्वमिज्जयदेक्ष्मुखं सुमनासुदध्यवोचुक्तावृसमो देव्योषुः हे गुच्च सर्वान् जम्बयन् सर्वास्त्वयातु धान्याः असोयस्ताम्रारुणवता बभ्रुतमङ्गलः एजे मागं रुद्राविदो दिक्षुरुदः सहस्राक्षरदेशुदेः निशीर्य श्रियानां मुखाजो नसुनामवः विद्यन्नः खवर्तुं शल्यो भाणवागमतः अनेशन्नस्य शवाभुरस्य निषङ्गतेः यादेः धर्मे ऋषमहस्ते भवति नमः तयास्मान् विश्वतस्मै कुमयः परिभुजः। ओम नमस्तेस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्यदिशाञ्जुते नमो नमः। वृक्षेभ्यो हर्येषेभ्यः पशूनां ते नमो नमो नमः। सस्मिञ्जराय द्विषीमते बुद्धीनां ते नमो नमः। बब्बुलुषाय व्याधिनेः अन्नानां ते नमो नमः। ओं हरिकेशाय पवित्नेः पुष्टानां ते नमो नमः। ओं भवस्य हित्येः रुद्राय ददामिने क्षेत्राणां ते नमो नमः। नमः सूताय हन्त्याय वनानां ते नमो नमः। नमो रोहिताय स्तुते वृक्षाणां ते नमो नमः। मन्त्रणे वाणिज्याय कक्षाणां ते नमो नमः। भवन्तये वारिवस्कृताः यौषधीनां ते नमो नमः। उच्चैर्घोषाय ग्रन्थेदेः पत्तीनां ते नमो नमः। कृत्स्नवेदाय धावदेः सत्त्वनां ते नमो नमः। नमः साहमानाय व्याधिनः आव्याधिनीनां ते नमो नमः। नमः खगुवानुषङ्गिणे स्थेनानां ते नमो नमः। निषङ्गिणैषधे मते तस्कराणां ते नमो नमः। नमो वञ्चते परिवञ्चते स्थायूनां ते नमो नमः। निचैर्वैर्द्रायारण्यानां ते नमो नमः। नमः सृगाभ्यो जिगांसत्वोः मुष्टिदां ते नमो नमः। नमः ईशबुद्भ्यो धन्वाबुद्भ्यश्च भो नमो नमः। नमः धन्वानेभ्यः प्रतिदधानेभ्यश्च भो नमो नमः। नमः यच्चद्वविश्रुतभ्यश्च भो नमो नमः। आसीनेभ्यश्चानेभ्यश्च भो नमो नमः। नमः सुबुध्वजाग्रभ्यश्च भो नमः। नमस्तिष्ठध्वजाभ्यश्च भो नमो नमः। नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमः। नमः स्वेभ्यो स्वपतिभ्यश्च भो नमः। ओम नमः मधुरनाम आव्यादिनेभ्यो विविध्यन्तेभ्यश्च भो नमो नमः। गुणाभ्यस्मीभ्यश्च भो नमो नमः। गुरुत्से नमः व्रातेभ्यो व्रातपतिभ्यश्च भो नमः। गणेभ्यो गणपतिभ्यश्च भो नमो नमः। विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमः। क्षुल्लकेभ्यश्च उन्मृतेभ्यश्च सेनाभ्यः सेनानीभ्यश्च भो नमो नमः। नमः क्षत्रभ्यो सिंहहेतुभ्यश्च भो नमो नमः। कुलालेभ्यो कर्मालेभ्यश्च भो नमो नमः। कुञ्जिष्टेभ्यो निषादेभ्यश्च भो नमो नमः। नमः शुक्रभ्यो नमो भवाय च रुद्राय च सर्वाय च वसुदेवाय च उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो ज्येष्ठाय कनिष्ठाय नमः। सोभ्याय च नमः। याम्याय च क्षेम्याय च नमः। उर्वर्याय च नमः। श्लोक्याय च हुन्याय नमो हुन्याय कक्ष्याय च नमः। श्रवाय च श्रवाय च नमः। आशुषेणाय च अत्रुधाय च नमः। शूराय च नदे च नमो वर्मणे च ब्रोधने च नमो भिल्मने च कवचने च नमो ऋषिङ्गिणजेषुधिमतीक्षणे च नमः स्वायुधाय च सुधन्वने च नमः। स्तुत्याधिपत्याय च काट्याय दीप्याय च सूर्याय च सरस्याय च नमो नाद्याय च वैशन्दाय नमो कूप्याय नमो मेघ्याय च
विद्युज्याय नम ईद्रियाय जातव्याय नमवाद्य रेश्म्याय वास्तव्याय वास्तुवाय च हर नमः सोमाय च रुद्राय धाम्राय च अरुणाय च संभवे यो भवे नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमोद्यान्मालोभ्य नमालोभ्य वृण्यनु सत्याय च नमः गुरमाणाय च अग्रदे च नमः नमः केतदे च वृक्षेतदे च नमो वः किरकेभ्यो देवानां हृदेभ्यो नमो क्षीणगेभ्यो नमो विच्छिन्नगेभ्यो नमान्मुद्रावेन्धसस्पदे धरिद्रो नीललोहितः येषां पुरुषाणामेषः पशूनामाभिर्मारो भवेषां किञ्चनामतो यादे रुद्रशिवादनो शिवविश्वाः भेषते शिवारुद्रस्य भेषति दयानो मृदुयुधे यमागरुद्राय तपसे कवर्दीक्षयद्वीराय सुम्नमस्मेदे सुरक्षाजनोः अदीज देवास्तु हि श्रुतङ्गर्तसंयुवानः मृगन्न भीमामुपहतुं राजरित्रे रुद्रस्तवानोन्यन्ते सहस्रणे रुद्रादिभूम्य तेषागं सहस्रयोजने व धन्वान् धन्वसे नमो रुद्रेभ्यः ये पृथिव्यां बकिटदीपने एन्दरिक्षदिवेषां नम्वादो वर्षमिषोस्तेभ्यो बकिटदीसि ఇదంతా తీసేరా వర్షమిషోస్తేభ్యో దశప్రాజిరదక్షిణాదిశో దశప్రదీచిరదో దీచిరోర్ధ్వాసేభ్యో నమస్తేనో మృణేందుదేంద్వేషుంభో జంభే దదామి త్రయంబకం యజామహే సుగంధ ప్రసాద్ మట జంభే దదామి త్రయంబకం యజామహే సుగంధిం పుష్ఠవర్ధన పూర్వారుగవందనాన్ మృత్యోర్ముక్షేమామృతాదు యోర్ద్రోగ్నయోహంసయోష धीरुद्रो विश्वभुवनः वेद तस्मै रुद्राय नमोऽस्तु यदे सहस्रमिदं वाचा मृत्योर्मर्त्यायन्द्वे तानि यज्ञस्य माजसः सर्वां जामे मृत्युवे स्वाहा प्राणानां ग्रन्थिररुद्रो मां शान्तयः तिरान्यनाः व्याय स्वाहा नमो रुद्राय विष्णवे मृत्युर्मे वाहि ॐ शान्तस्यानन्देः अग्ना विष्णुदेः ओम दक्षिणोरावणीय महे गात्मिकयाः गात्मिकमिदे देवी स्वस्त्रस्मः सुस्मरेभ्यः वोर्ध्वञ्जिगादुवेषु सन्नाश्रुते सञ्जुश्रुतेः ओम शान्तिस्यान्तेः सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपादोः सभोमिं विश्वदोर्त्वाः अत्यतिष्ठद्दिशाङ्गुणं पुरुषे वेदकं सर्वं यद्भूतं यस्सूयः उदामृतत्वसेजानः सन्नेनाद्रुतेः एदावानस्य महिमाः अदोध्याया गुप्तपुरुषः पादोचेह भवात्मः ततो विश्वं चक्रामतो शासनानत्नेभिः तस्मात् विराडजायताः विराजो अधिपुरुषः सजातोच्चिर्सः पश्चाद्धूमिमुदोभ्रः चतुर्षेण हविषाः देवायध्यज्ञन्तन्भानाः अभद्रन् पुरुषं वसन्तं यज्ञं ऋषेः प्रोक्षण्णो पुरुषं जातमकृतः तेन देवायन्द्रसाध्या ऋषेस्ते तस्माज्जज्ञात् सर्वोदरसामानिग्रहे छन्दागुंसेजिज्ञरे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसप्रचादोः तमेवं विद्वानमृतेः बोधेः नान्यपन्था विद्यतेनाय प्रजाजायमानो बहुधा विजायते तस्य धीरापरिजानन्दयोर्मरीचीन प्रदीनामृतसह यो देवेभ्यदपदेः यो देवानां पुरोहितपूर्वो यो देवेभ्यो जातः नमोर्जाय ब्राह्मणे ऋतुं ब्राह्मणेन महृतं ब्राह्मणेन तदेवाः अग्रे ददपुण्यचाले अग्रे ददपुण्यस्वयं ब्राह्मणोद्यात् तस्य देवाग्निहिरिस्तदे लक्ष्मीस्वत्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपमश्नुव्यातम् इष्टं मनुष्याणाः मम मनुष्याणाः सर्वं मनुष्याणाः ओं तच्छयोरावणे महे गात्मिकयाः गात्मिकविदे देवी स्वस्त्रस्माः तस्मान्भ्यः वोर्ध्वञ्जिगादुभेषु शन्नोऽस्तुध्वदेः सञ्चतुष्पदेः ॐ शान्तिस्यान्तेः ॐ दक्षयोरावणे महे गात्मिकयाः गातुमिकमिदे देवी स्वस्त्रस्माः तस्मान्भ्यः वोर्ध्वञ्जिगादुभेषु शन्नोऽस्तुध्वदेः सञ्चतुष्पदेः ॐ शान्तिस्यान्तेः सहस्रशीरुषा पुरुषः सहस्राक्षसहस्रपादो सभोमिषुदोर्त्वाः अद्यतिष्ठद्दिशाङ्गुलं पुरुषे वेदं सर्वं यद्भूतं यश्च भूयः
उतामृतत्वसेदानाः तन्नेनाद्रोदेः एतावानत महिमाः अदोऽध्याय गुप्तपूरुषः पादोऽस्येहाभवात्मः ततो विश्वं जयकरामतोः स्यादनानस्माद्विराडजायताः विराजोतिपुरुषः सजातोत्तरदाः पश्चाद्धो मिथोप्रः यत्पुरुषेण हविषाः देवायत्यज्ञन्तन्भानाः अवत्नन् पुरुषं वसन्तं यज्ञं ऋषेः प्रोक्षन् मृषञ्झातमकृतः तेन देवायन्त साध्या ऋषेस्तेः तस्माज्जज्ञात् सर्वभूतर्थसामान्यगिरेः छन्दागंशागान्धेः हिरण्यवर्णां हृणीं सुवर्णरजतस्रजः चन्द्रां लक्ष्मीं जातवेदो ममावः तामावः जातवेदो लक्ष्मीर्वाम्निः यस्यां हिरण्यं देङ्घामश्वमृषाणः यस्वदेवरेतो भूत्वा जुहयादाज्यं नः श्रेयः कामस्वेदानन्दगर्धमस्येवाः चिकिरे दैत्यविश्रुताः स्वयं श्रीदेवदेवताः पद्मानने पद्मोरुः पद्माक्षी पद्मसम्भवेः त्वं मां भदस्य पद्माक्षीर्न किं लवाम्यहो अश्वदाय दुर्वदाय लदाय महादनेः धर्मे सुदां देवी सर्वकामार्थिस्ते पुत्रभौनदमात्सर्य न क्रोधो न धमात्सर्यन्न लोभो नाशुमाते भवन्ति कृतपुण्यानाः भक्तानां ऋषोत्तमेः ओम शांति शांति आकुला ओम शांति शांति ओम आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनेभ्यश्चराहवे केतवे नमो नमः ओम आकृष्णेन साक्तमानुवेशेन मृतमर्चिञ्च हिरण्येन सवितारथेना देवो याते भुवनान् विष्णुः आज्ञं दूतं भृणेमहे होतारं विष्णुवेदसमः अस्य यज्ञस्य सुकृतमः ओम शान्ति शान्तिः आप्याय सुसमेतेः विश्वतस्वामवृष्टयोः भवाबाधस्य संगतेः अग्निमूर्धादिवक्षोद्भुतेः ओम गौरी माय सलीला दक्षोदि बड़े बड़ पట్టుకుంటాడు అక్కడి నుంచి బడే బड़ పట్టుకుంటాడు బడే अग्निमूर्धादिवक्षोद्भुतेः ओम अग्निदूतं हृणेमहे उदारं विश्ववेदसमः अस्य यज्ञस्य सुकृतमः ओम शान्ति शान्तिः ओम अग्निकया अग्निमूर्धादिवक्षोद्भुते पृथिव्यायमपाग्नितां स्वाग्निष्ठामयञ्च पुनः गृह्णोग्स्वाद बृहस्पतेय दर्योरहाध्युमद्वादेः क्रतुमध्यनेषु युध्येते चतुर्दास्म ऋणञ्चित्रं शान्तिः ब्रह्मयज्ञानमृतमृतं सुपुत्र्या उपमाः स्विष्टाः तदस्तयोरेः वंशान्तेः शुक्रन्ते अन्यद्धदन्तेः अन्यद्भिषुरुविहरमद्विश्वायमायः वसस्वदावोद्राते उष्णन्नादसुः समग्नरग्नभिस्कराः तन्नस्थवतु सूर्यश्चम्बादो वा दुर्वादुरः कयानस्त्र गन्धमेन्द्रः पशुपति ओम कयानस्त्रा भवतूति सदा वृतसगाः कयाश्या वृताः केतुं नो मित्रस्यं वरुणा जन्नो भवत्युर्माः शन्न इन्द्रो बृहस्पते नमो ब्रह्मणे नमो सुग्नेः नमो पृथिव्येः नमो वाचे नमो वाचस्पते नमो विष्णवे बृहदे करोमि ओम शान्ति शान्तिः शन्नो मित्रस्यं वरुणा शन्नो भवत्युर्माः शन्न इन्द्रो बृहस्पते नमो ब्रह्मणे नमो सुग्नेः नमो पृथिव्येः नमो वाचे नमो वाचस्पते नमो विष्णवे बृहदे करोमि ओम शान्ति शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधेतमस्तु मा विद्विषावहै ओम शान्ति शान्तिः आकृष्यां सहानि शन्नो मित्रस्यं वरुणः शन्नो भवत्युर्माः शन्न इन्द्रो बृहस्पते नमो ब्रह्मणे नमो सुग्ने नमो पृथिव्ये नमो वाचे नमो वाचस्पते नमो विष्णवे बृहदे करोमि ओम शान्ति शान्तिः शन्नो मित्रस्यं वरुणः शन्नो भवत्सर्वमान् शन्न इन्द्रो बृहस्पते नमो ब्रह्मणे नमो सुग्ने नमो पृथिव्ये नमो वाचे नमो वाचस्पते नमो विष्णवे बृहदे करोमि ओम शान्तिः शन्नो मित्रस्यं शन्नो भवत्युर्मः शन्न इन्द्रो बृहस्पते नमो ब्रह्मणे नमो सुग्ने नमो पृथिव्ये बृहस्पते नमो ब्रह्मणे नमो सुग्ने नमो पृथिव्ये नमो वाचे नमो वाचस्पते
नमो विष्णवे बृहदे करोमि। ओम शांति शांति। शन्नो मित्र शन्नो भवचोर्मः शन्नेन्द्रो ब्रह्मणे नमो सूचने चमुदो चलता शन्नो मित्र शन्नो भवचोर्मः शन्नेन्द्रो बृहस्पति नमो ब्रह्मणे नमो सूचने नमो पृथिवे नमो वाचे नमो वाचस्पते नमो विष्णवे बृहदे करोमि। ओम शांति शांति। शन्नो मित्र शन्नो भवचोर्मः शन्नेन्द्रो बृहस्पति नमो ब्रह्मणे नमो सूचने नमो पृथिवे नमो वाचे नमो वाचस्पते नमो विष्णवे बृहदे करोमि। ओम शांति शांति। विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्ने रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्यदि नमो हिरण्यवाहवे सेनान्यदिशाञ्जुते नमो नमः वृक्षेभ्यो रेषेभ्यः पशूनां नमो नमो नमः तस्मिञ्जराय द्विषीमते पत्तीनावतुनिलु पत्तीनां नमो नमः ओं बब्बुलुषाय व्याधने अन्नानां नमो नमः ओं हरिकेशाय पवित्रे पुष्ठानां नमो नमः ओं भवस्य हेचे रुद्रायाः तथा विने क्षेत्राणां नमो नमः सूताय हन्त्याय वनानां नमो नमः ओं नमः रोहिताय स्तुते वृक्षाणां नमो नमः ओं मन्त्रणे वाणिज्याय कक्षाणां नमो नमः ओं भवन्तये पारिवत्कृताय औषधीनां नमो नमः उच्चैर्घोषाय ग्रन्थयते पत्तीनां नमो नमः कृष्णवेदाय धावते सत्वनां नमो नमः ओं नमस्तः मानाय आव्याधनीनां नमो नमः नमः खगुवाय ऋषिङ्गिणे सेनानां नमो नमः ओं ऋषिङ्गिणैषधीमते उत्तराणां नमो नमः ओं नमो वञ्चते परिवञ्चतिष्ठायूनां नमो नमः निचैर्वे प्रचरायारण्यानां नमो नमः ओं नमस्कृग जो जिगाविद्वांशदां नमो नमः अमैषमुद्भ्यो नमो भवाय रुद्राय सर्वाय पुष्परे उग्राय भीमाय नमो अग्रे वदाय च ओं शान्ति शान्ति। शन्नो मित्रस्य शन्नो भवचोर्मः शन्नेन्द्रो बृहस्पति नमो ब्रह्मणे नमो सुग्ने नमो पृथिवे नमो वाचे नमो वाचस्पते नमो विष्णवे बृहदे करोमि। ओं शान्ति नमः ओं विश्वेश्वराय नमः ओं वीरभद्राय नमः गणनाथाय नमः ओं प्रजापते नमः ओं हिरण्यरेतनु दुर्दर्शान् गिरिजानु अनघाय नमः ओं भुजङ्गाः भूषणानु गिरिधन्वे नमः गिरिप्रियाय नमः ओं भगवते नमः सूक्ष्मनु जगद्व्यापिने नमः ओं व्योमकेशाय नमः महादेवदिगाय नमः स्थानमेवं दिगम्बराय नमः शुद्धविग्रहाय नमः शाश्वताय नमः गन्धर्वाय नमः दक्षाधुरहराय नमः ओं हराय नमः परमेश्वराय नमः ओं श्री शंभुलिंगेश्वर भगवान देवताभ्यो नमः नानाविध परिमलं दुर्वाक्षसं प्रयामे धूमाग्रामयामि दुर्षं व्याधतो नमः नैवेद्यं भूर्भुवस्वस्मिन्गोदिष्यत् दियोयं श्री शंभुलिंगेश्वर भगवान देवताभ्यो नमः घोरेभ्यः मङ्गलनीरान्दर्शयामि ओं सम्राजं च विराजं च अभिश्रेर्याजनुग्रहे लक्ष्मीराष्ट्रस्ययामुखे दयामाधिकं सृजां सुन्दरश्रीरस्तो समस्तो सन्मङ्गलानि भवन्तु नित्यश्रीरस्तो नित्यमङ्गलानि भवन्तु हिरण्यवासमुदो पूर्णं दधाति पदव्योधाने देवता ब्रह्मभारते एकदैव यजमानायुस्तेजो ददाति साम्राज्यं भोजं स्वराज्यं विराज्यं पारमेश्वराज्यं महाराज्यमाधिपत्यमेव समन्तपर्यायिष्याः मंगलं कौसलेन्द्राय महानीगुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मंगलं मंगलं भगवान् विष्णोः मंगलं मधुसूदनाः मंगलं पुण्डरीकाक्षो मंगलं गरुडध्वजः शंभुलिंगेश्वर भगवान् देवता नमः सज्जो जातं प्रपद्यां सज्जो जाताय वै नमो नमः भवे भवेनां भवे भवस्वान् भवद्वाय नमः ओं वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमो कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रबधनाय नमो सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वद्रेभ्यो
नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रं प्रचोदयात्। सम्राजं च विराजं चाभिश्रेर्याजनुग्रेः लक्ष्मीराष्ट्रस्य यामुगे तयामादु श्रीरस्तु समस्त सन्मङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु हिरण्यपात्रमदो पूर्णं दधाति पदव्यवसाने देवता ब्रह्मणभारते एकदेव यजमानायुस्तेजो ददाति साम्राज्यं भोजं स्वाराज्यं मेराज्यं पारमेश्वराज्यं महाराज्यमादेवत्यमहं समन्तपर्याश्या हिरण्यपात्रमदो पूर्णं दधाति पदव्यवसाने एकदा ब्रह्मणभारते एकदेव यजमानाः आयुष्ठेजो ददाति साम्राज्यं भोजं स्वाराज्यं मेराज्यं पारमेश्वराज्यं महाराज्यमाधिपत्यमहं समन्तपर्याश्या लक्ष्मी गणपते नमः सुब्रह्मण्येश्वर अखिलांड कोटि ब्रह्मांड नायक लक्ष्मी वेंकटपति लक्ष्मी नृसिंहदेवताभ्यो नमः आनंद कर्पूर नीराजयामि जय रमान गोविंद पार्वतीपते हर हर महादेव। विश्वतपरमा नित्यं विश्वनारायणमरिं विश्वमेवेदं पुरुषस्तद्विश्वदेवते पदं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमुच्युतः नारायणं महाज्ञ विश्वात्मानं परायणः नारायणो ज्योतिरात्मा नारायणपुरः नारायणपुरं ब्रह्म तत्त्वं नारायणपुरः नारायणो ध्याध्यात्म नारायणपुरः यच्चकिञ्चित् जगत्सर्वं दृश्यते श्रूयते अन्तर्वहिस्त्रं व्याप्य नारायणतः अनन्तमवेङ्गवेगं समुद्रेन्तं विश्वसिंहः पद्मघोषप्रतीकं नृसिञ्चाभितोमुखम् अधो निश्यावदस्यान्तेनाभ्यां वर्धिष्यते ज्वालमालाकुलं भादुश्चायतन्महादो सन्ततकं शिलाभिसृम्भत्या घोषणो तस्यान्ते ध्रुवं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितो तस्य मध्ये महानग्रविश्वार्धवृषलोकः सोग्रभुक्तिं तिष्ठन्नहारमजकवेः तेजगोर्जुमदस्याय रश्मिजस्तस्यन्ततः स्वन्तापयति सन्देहमापादधर्मस्यारः नेवार्जुगोर्तन् वेदाभास्तुस्तन्योमः तस्याशिखायां जीवनात्मा व्यवस्थितः सब्रह्म सस्यपुस्तः हरिश्चेन्द्रसोक्षरं सुराट् ओं राजाधिराजाय वृतयसाहिने नमो वयं वै श्रवणाय कूर्महे समे कामान् कामकामाय मुख्यो कामेश्वरो वै श्रवणो जातो कुबेराय वैष्णवाय महाराजाय नमः ओं तद्ब्रह्म ओं तद्वायु ओं तदात्मा ओं तत्सत्य ओं तत्सर्वं तत्पुरुषो नमः अन्तःश्रद्धे भूतेषु हायां विष्णुमूर्तिषु त्वमेघ्यस्वं वषड्गारस्वं रुद्रस्वं रुद्रस्वं विष्णुस्वं ब्रह्मत्वं प्रजापतेः त्वं तदा बाभो ज्योतिरस्वं त्वं ब्रह्म भूर्भुवस्वं ईशान सर्वविद्या ओं सत्यो जातं प्रपद्यां सत्यो जाताय वै नमो नमः भवे भवेनाथ भवे भवस्वान् भवोद्वाय नमः वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोर घोरद्रेभ्यः सर्वेभ्यः सर्वद्रुवेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशान सर्वविद्यानमीश्वरसुरभूतानां ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्मा शिवो मे अस्तु सदा शिवों नमो हिरण्यवर्णाय हिरण्यरूपाय अंबिकापतये पशुपतये नमो नमः। हे गंगा पार्वती सहित शंभुलिंगेश्वर अर्धनारीश्वर देवताभ्यो नमः। लक्ष्मी गणपते दिव्य मंत्रपुष्पयामि आत्म प्रदक्षिण नमस्कारं प्रयामि पुनः पूजाञ्च गृहे छत्रमाच्यादयामि श्यामरं विजयामि नृत्यन्द्रजयामि गजानारोहयामि अश्वानारोहयामि समस्त राजोपचार भक्तियोपचार शक्तियोपचार पूजां समर्पयामि भगवान् सर्वात्मकायत्वं परमेश्वरार्पणमस्तु। हर नमः पार्वतीपतये हर हर महादेव। सर्वे जना सुखिनो भवन्तु। जय शंभु।
శ్రీ గురుభ్యో నమః. హరి ఓం. సర్వే జనా సుఖినో భవంతు. విజయవాడలోని మొగలరాజపురంలో శివాలయం ఇది. గంగా పార్వతీ సమేత శంభలింగేశ్వర స్వామి వారు ఇక్కడ అర్ధనారీశ్వరాలయం ఇది. ఇక్కడ ఈ శివలింగంలో ఉన్నటువంటి విశేషం ఏంటంటే ఈశ్వరుడు అమ్మవారు కలిసి ఉంటారు. అట్లాగే ఇది చాలా పూర్వం దేవాలయం, 7వ శతాబ్దం నాటి దేవాలయం చెప్తున్నారు. మేము ఇక్కడ గుళ్ళో అర్చకులం. ఈ దేవాలయం మేనేజ్మెంట్ చెరుకూరు నాగేశ్వరరావు, వాళ్ళ అబ్బాయి సతీష్ బాబు గారు, వాళ్ళంతా కూడా ఈ కార్యక్రమాలు ఈ దేవాలయం యొక్క నిర్వహణ చేస్తుంటారు. ఇక్కడ భక్తులు చాలా విశేషంగా వస్తుంటారు. అర్ధనారీశ్వరాలయం కావున సోమవారాలు విశేషమైన పర్వదినాలు, కార్తీక మాసం, మహాశివరాత్రి ఇటువంటి రోజుల్లో విశేషంగా పూజలు, అభిషేకాలు, స్వామివారి అలంకారం విశేషంగా జరుగుతుంది. అట్లాగా ఈ దేవాలయం యొక్క విశేషం అన్నమాట. ఈ దేవాలయంలో ప్రతి నెల అమావాస్యకి ముందర త్రయోదశి నాడు సాయంత్రం స్వామివారికి, నందీశ్వరుడికి విశేషంగా ప్రదోషకాలంలో నందీశ్వరుడికి, ఈశ్వరుడికి ఒకే టైంలో అభిషేకం జరుగుతుంది. ఈ కార్యక్రమానికి చాలా విశేషంగా భక్తులు వచ్చి స్వామివారి అభిషేకాలు, పాలు, పెరుగు, తేనె, పంచదార, విశేష పళ్ళ రసాలతో స్వామివారికి అభిషేకం, తర్వాత హారతులు, నీరాజల, మంత్రపుష్పాలు ఇవన్నీ కూడా విశేషంగా అలంకారం జరుగుతుంది. ఈ కార్యక్రమం ప్రతి నెల అమావాస్యకు ముందు త్రయోదశి నాడు సాయంకాలం జరుగుతుంది. ప్రదోష అభిషేకం అని జరుగుతుంది.